नारिकेलोदकं स्नपयामि क्षीरोदकं सन्निधिं गुरु श्रीमात्रे नमः अनुకుంటూ ఉండండి ఓం ఆప్యాయ స్వస్మేదిదే విశ్వతః సోమ వృష్ణియం భవాజస్య సంగదే दुर्गा देवताभ्यो नमः इति क्षीरेण स्नपयामि ओम आप्याय स्वस्मेदिदे देवताभ्यो नमः इति क्षीरेण स्नपयामि मातरः तस्मात् नमामो शिक्षाय मधा आपो आयुगुं शितारिषतो श्री दुर्गा देवताभ्यो नमः ओम धदिक्रावर्णो अकारशं विष्णोरस्य वाजिनः सुरभिनो मुखाकर्त्राणम् आयुगुं शितारिषतो नमोर्जे ददातना हेरणाय चक्षे योगस्मृतमोरसादस्य वायेतेनः शतेरो मातरः तस्मात् स्नापम् ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वसुचिनः छिद्रेण वसो सूर्यरश्मिभिः दुर्गादेवताभ्यो नमः इति ओम आपोष्टामयो भवस्थानमोर्जे ददातना हेरणाय चक्षे योगस्मृतमोरसादस्य वायेतेनः नक्तमदोषे मधुपात्रिकर्जः अग्नोपितः ताभ्यः दुर्गादेवताभ्यो नमः मधुना स्नानं समर्पयामि या देवी सर्वभूतेषु स्वादु पवसन्वाया जन्मने स्वादु मित्राय वरुणाय बृहस्पतिभ्यः दुर्गादेवताभ्यो नमः शर्करा स्नानं स्नपयामि ततः शुद्धोदकं गंगे च मुने च वा गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी पंचविख्याता पंचगंगा प्रकीर्तिता दुर्गादेवताभ्यो नमः तद शुद्धोदक स्नानं धनान् मृत्योर्मुक्षयमामृतात् देवताभ्यो नमः वचम तल्ली देवताभ्यो नमः इति भस्मोदकेन स्नपयामि दुर्गा देवताभ्यो नमः ओम सुमंगलीर्यं वधूरिमागं समेत पश्यता सौभाग्यमस्ते दत्वा यादार्यं वधूरिमागं समेत पश्यता सौभाग्यमस्ते दत्वा यादास्तं विपरेतना दुर्गां देवताभ्यो नमः वचम तल्ली देवालय देवताभ्यो नमः श्री देवताभ्यो नमः करेशनें ईश्वरेगुं सर्वभूतानां कामिहोपक्वये श्रियं दुर्गा देवताभ्यो नमः ओचम तल्ली देवालय देवताभ्यो नमः देवताभ्यो नमः ने दुर्वारोहन्तु पुष्पणे उदाश्च पुण्डरे एकानि समुद्रस्य गृहाय मे ओचम तल्ली देवताभ्यो नमः दुर्गा देवताभ्यो नमः इति हरिद्रोदकेन स्नपयामि द्रव्याणि समर्पयामि अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्दुर्गान् विश्वा पुष्पवृद्धि सुगंध परिमल द्रव्याणि समर्पयामि तदनन्तरेण शुद्धो वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमान् अपान् पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेदा आयतनवान् भवति दुर्वारोहन्तु पुष्पणे ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षति दुर्गान् विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा जलन्तीं वैरोचनीं कर्षुदुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्त दुर्गान् विश्वा पुष्पवृद्धि बहुलान् पूर्वे भवातोकाय तनयाशय्यो विश्वानि नौ दुर्गः जातवेद सिन्धुन्ननाव दुरितादिपर्षे अग्ने अत्रिवर्मनसा गृणानो स्माकं भोद्यपिता तनूराय सुसमेधिते विश्वतः सोम वृष्णियं भवावाजस्य संगदे दुर्गा देवताभ्यो नमः ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षति दुर्गान् विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा जलन्तीं वैरोचनीं कर्मफले जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्त दुर्गान् विश्वा पुष्पवृद्धि बहुलान् पूर्वे भवातो